गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम अहमजानि गर्भधमा त्वमजासि गर्भधम्मा गायत्री तिष्ठुप् जगत्यनुष्ठुप् पङ्क्त्या सह बृहत्युष्णिः काकुक्षुचिभिः साम्यान्तु त्वा द्विपदा जाच दुःपदा त्रिपदा जाच षट्पदाः विछन्दा जाच सछन्दाः शुचिभिः साम्यन्तु त्वा सोमाः सह छन्दस आवृतः सह प्रमारिखयः सप्तदेव्याः पूर्वे काम्पन्त मनुदृश्य धीरा अन्वालेभिरेरथ्यो नरस्मिन्न जज्जाग्रतो दूरमुदेति देवन्तदु सुप्तस्य तथैवेति दूरङ्गमञ्ज्योतिघान् ज्योतिरेकान् तन्मे मनः शिवसङ्कल्पमस्तु कर्माण्यपशो मनीषिणो जगे गृण्वन्ति विदते कुधीराः यदपूर्वं जक्ष्यमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु जेनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं जेन यज्ञस्थायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु तस्मिन् च सामजो मुखे यस्मिन् प्रतिष्ठिता रतना भाविवाराः यस्मै चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वानिव जन्मनुक्य निनीयते सुविर्वाजिन इव हृत्प्रतिष्ठन् जदजिरञ्जविष्ट तन्मे मनः शिवसङ्कल्पमस्तु